इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी विपद् प्रतिरोधी अवसंरचना 2025 इति विषयिकम् अन्ताराष्ट्रिय सम्मेलनं सम्बोधयन् अफ्रीकीय संघस्य सम्मेलने सम्मिलिते सति प्रसन्नतां प्रकटितवान्। विश्व बैंक इत्यस्य प्रतिवेदनानुसारं भारते गतैकादशवर्षेषु प्रायः 27 कोटिजनाः आत्यन्तिकदरिद्रतातः मुक्ताः अभवन्। एनडीए इति प्रशासनस्य एकादशवर्षपूर्तौ प्रधानमन्त्री नरेन्द्र मोदी कृषकाणां कल्याणाय सर्वकारस्य प्रतिबद्धता सुदृढा अस्तीति प्रतिपादितवान्। आगामीनि 7 दिनानि यावत् पूर्वोत्तरप्रदेशे वर्षायाः प्रवृत्तिः भविष्यतीति ऋतुविज्ञानविभागेन पूर्वानुमानितमस्ति। बलिदानस्य पर्व ईद उल अजहा देशस्य विभिन्नेषु भागेषु धार्मिकोत्साहेन सह मुस्लिम धर्मावलम्बिभिः आचर्यते। अपि च नार्वे चतुरङ्गक्रीडायां विश्वविजेता डी गुकेशः तृतीयस्थानं, मैग्नस कार्लसन इत्यसौ च उपाधिम् अवाप्नोत्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य अफ्रीका संघस्य 25+200तमवर्षस्य आपद अवरोधि मूल संरचना सम्मेलने भागग्रहणे प्रसन्नतां प्रकटितवान्। CDRI इति संघम् आभासीय माध्यमेन सम्बोधयता प्रधानमन्त्रिणा कार्याचरणकार्यक्रमाणां परिकल्पनया सह विकासशील राष्ट्रेभ्यः वित्तोपलब्धता च भवत्विति सुनिश्चेतुं सबलं स्वविचाराः प्रकटिताः। We must design actionable programs and ensure developing nations access to finance. We consider small island developing states as large ocean countries. Due to their vulnerability, they deserve special attention. Strengthening early warning systems and coordination is crucial. This helps timely decisions and effective last mile communication. श्रीमोदिना आशा प्रकटिता यत् अस्मिन् सम्मेलने चर्चायां विभिन्नेषु विषयेषु विचारः भविष्यतीति। प्रधानमन्त्रिणा मोदिना फ्रांसदेशस्य राष्ट्रपतेः एमेन्युएल मैक्रों इत्यस्य भारताय समर्थनप्रदाने तस्मै धन्यवादाः प्रदत्ताः। एतत् सम्मेलनं प्रथमवारं फ्रांसदेशे आयोजितमस्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य भारतीय कृषकाणां कल्याणार्थं सर्वकारस्य प्रतिबद्धता पुनरुद्घाटिता। केन्द्रस्य एनडीए सर्वकारस्य एकादशवर्षपूर्तौ देशस्य परिश्रमि कृषकाणां सेवा सर्वकारस्य सौभाग्यम् अस्तीति श्रीमोदी अवदत्। तेनोक्तं यत् गतैकादशवर्षेभ्यः सर्वकारस्य विभिन्नाः उपक्रमाः कृषकाणां समृद्धिं वर्धितवन्तः, कृषिक्षेत्रस्य समग्र परिवर्तनम् अपि सुनिश्चितं कृतवन्तः इति। सा अवदत् यत् सर्वकारेण मृत्तिका स्वास्थ्यं सिंचनेत्यादिषु विषयेषु ध्यानं दत्तमस्ति, येन कृषकाः अत्यधिकतया लाभान्विताः भवन्तः सन्ति। श्रीमोदी अवदत् यत् आगामिनि काले कृषकाणां कल्याणार्थं सर्वकारस्य प्रयत्नाः अधिकशक्त्या सञ्चालयिष्यन्ते इति। 11-12-2000तमवर्षतः 22-23-2000तमवर्षपर्यन्तं 27 कोटिजनाः अतिदरिद्रतायाः उपरि आनीय भारतेन आत्यन्तिका प्रगतिः कृता इति विश्वब्याङ्क इत्यस्य नवीनतमदत्तांशानुसारं, यत्र आत्यन्तिकदारिद्र्यम् 11-12-2000तमवर्षे 0.27% आसीत्, तत्रैव 22-23-2000तमे वर्षे केवलं 0.3% यावत् महत्वपूर्णरूपेण न्यूनीकृतमस्ति। अस्य अधिकांश प्रगतिः उत्तरप्रदेश, महाराष्ट्र, बिहार, पश्चिमबंगाल, मध्यप्रदेश इत्यादिषु राज्येषु अभवदिति विश्ववित्तकोषेण सूचितम्।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। लोकसभायाः अध्यक्षः ओम बिर्लावर्यः अद्य अवदत् यत् भारतं सर्वदा विधिप्रशासनस्य वैश्विकसहयोगस्य विश्वमञ्चे संवादस्य च आवश्यकतायाः समर्थनं करोति। ब्राजीलदेशस्य ब्रासिलियानगरे आयोजिते एकादशे ब्रिक्स संसदीय सम्मेलने भारतीयप्रतिनिधिसङ्घस्य नेतृत्वे चलच्चित्रीयसन्देशं प्रसारयन् श्री बिर्लावर्यः सूचितवान् यत् ब्रिक्स राष्ट्राणां मध्ये संसदीय सहकारं सुदृढं कर्तुं सार्थकं संवादं विचाराणाम् आदानप्रदानं सहभागिप्रतिबद्धताञ्च भवेदिति सः अकथयत् यत् ब्रिक्स देशाः पहलगाम क्षेत्रे आतङ्काक्रमणस्य निन्दाम् अकुर्वन् संयुक्तप्रयासमाध्यमैः आतङ्काक्रमणं विरुध्य शून्यसहिष्णुतायाः नीतिं स्वीकर्तुञ्च अवधानं दत्तवन्तः इति च। डिक्लेरेशन में ब्रिक्स देशों ने माना कि आतंकवाद के खिलाफ हमें सामूहिक लड़ाई लड़नी होगी। उन्होंने भारत में 22 अप्रैल को पहलगाम कश्मीर में हुई आतंकवादी घटना की निंदा की और साझे प्रयासों से मिलकर आतंकवाद के खिलाफ जीरो टॉलरेंस की नीति बनानी चाहिए। भारत के प्रधानमंत्री जी ने भी विश्व के देशों को आह्वान किया था कि सभी विश्व के देशों को आतंकवाद के खिलाफ जीरो टॉलरेंस की नीति बनानी चाहिए। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य भारत यूनाइटेड किंगडम इत्येतयोर्मध्ये सद्यः सम्पन्नं मुक्तवाणिज्यिकसमन्वयेन सह द्विपक्षीय योगदान सम्मेलनञ्च महत्वपूर्णम् इति अवोचत्। नवदिल्ल्यां यूके विदेश सचिवेन डेविड लैमी इत्यनेन सह मिलित्वा डॉक्टर जयशंकरः अवदत् यत् एषा सन्धिः न केवलं द्विमार्गीय व्यापारं निवेशञ्च प्रवर्धयिष्यति अपितु उभयराष्ट्रयोर्मध्ये द्विपाक्षिकसम्बन्धैः सह अन्येषु सामरिकपक्षेष्वपि सकारात्मकप्रभावं जनयिष्यतीति। सः अवदत् यत् आपूर्तिमूल्यशृङ्खलानां सुदृढीकरणेऽपि अस्य योगदानं भविष्यतीति। डॉक्टर जयशंकरः पहलगाम इत्यत्र बर्बरता आतङ्काक्रमणस्य दृढनिन्दायै आतङ्कवादं विरुध्य कृते युद्धे च भारतस्य समर्थनाय यूके सर्वकारं प्रति साधुवादान् प्रेषितवान्। सः अवदत् यत् भारतम् आतङ्कवादं विरुध्य शून्यसहिष्णुतायाः नीतिम् आचरति। सहभागिनश्च तदवगच्छन्त्विति अपेक्षते। केन्द्रीय कृषि कृषक कल्याण मन्त्रिणा शिवराज सिंह चौहानेन उक्तं यत् भारतदेशः विकसित राष्ट्रनिर्माणे कृषिक्षेत्रीय परिष्कारपूर्वकं कृषकाणाम् इतोप्यधिक समृद्ध्यै च प्रतिबद्धः अस्ति इति। सः कृषकान् वैज्ञानिकानां वचनं श्रुत्वा तेषां परामर्शाणाम् उपयोगेन स्वकार्यं सुदृढं कर्तुं विकसितकृषिसङ्कल्पाभियानस्य आधिक्येन लाभं ग्रहीतुं च प्रोत्साहितवान्। सः अद्य मध्यप्रदेशस्य सीहोर जनपदे एकस्मिन् कार्यक्रमे प्रवदन् आसीत्। आयोजने 51 कोटिरूप्यकाणां विकासपरियोजनानां प्रारम्भोऽपि तेन विहितः। भारतीय ऋतुविज्ञान विभागेन अद्य मध्यप्रदेशे मराठवाड़ेति क्षेत्रे नागालैंड प्रदेशे मणिपुरे मिजोरम प्रदेशे त्रिपुरा राज्ये च प्रचंड वृष्टिः भविष्यतीति पूर्वानुमानं कृतमस्ति। ऋतुविज्ञान विभागानुगुणम् आगामीनि 7 दिनानि यावत् पूर्वोत्तरक्षेत्रे वृष्टिः निरन्तरतया भवितुमर्हति। केन्द्रीय उपभोक्तृ संरक्षण प्राधिकरणेन सर्वेभ्यः ई-वाणिज्यमञ्चेभ्यः परामर्शः प्रसारितोऽस्ति यत् तेषां मञ्चाः कपटानुचितव्यापारव्यवहारेषु संलग्नाः न भवेयुरिति सुनिश्चितं कर्तुम् आवश्यकोपायाः स्वीकुर्युरिति। एकस्मिन् वक्तव्ये उपभोक्तृकार्यमन्त्रालयः अवदत् यत् सर्वे ई-वाणिज्यिकमञ्चाः 3 मासेषु वाणिज्यिकव्यवहाराणां कृष्णरूपाणि ज्ञातुम् आत्मपरीक्षणाय सूचिताः सन्ति। बलिदानस्य पर्व ईद उल अजहा इति देशस्य विभिन्नेषु भागेषु धार्मिकोत्साहेन मुस्लिमधर्मावलम्बिभिः आचर्यते। अवसरेऽस्मिन् राष्ट्रपतिना प्रधानमन्त्रिणा उपराष्ट्रपतिना च देशवासिभ्यः ईद उल अजहा इति पर्वणः शुभकामनाः प्रदत्ताः इति वार्ताः।